भवते नान्यः पन्थाः यदि जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विशायते तस्य धीराः परिजानन्ति योनिम् परिचीनां पदमिच्छन्ति वेदजः यो देवेभ्यो आदमति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋण यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ऋष्ठ ते लक्ष्मीश्च पत्न्यो वासुदेवाय धीमहि विष्णुपत्ने च धीमहि लक्ष्मी प्रचोदयात् ॐ वज्रणकाय विद्महे दीष्टदङ्घृष्टाय धीमहि तन्नो नारसिंह प्रचोदयात् बोल लक्ष्मी नारसिंह भगवान् की जय।